this class starts, no, I'll be here. Then I'll make you host and then I'll leave. Okay. Hare Krishna. Yes, Mataji. Hare Krishna. 1 minute. I'll just do the bhajan part. The small bhajan I will do. Yes. Hare Krishna. Yeah. There's something. Who's sharing? Hare Krishna. I only started, Mataji. But I didn't give you access. How could you do it? Oh, good then. I don't know, Mataji. Yeah. That means you have to share. Means you have access. There is an option. I just tried if I could, so it's coming, Mataji. Oh, great. Then you can just try sharing the screen. But the students have to come, no? So till that you keep. I'll just go till the chapter 1 and I'll stop till there, No, just Mataji. keep it I'll that way. just No keep it till problem. that. Till that time, you keep it like that. Don't come out of it. But this is which book you're sharing? Bhagavad Gita. This is for last Ekadashi also I have shared the same thing. Mataji only shared, Mataji. Because this is with Ranna text. Mataji have shared. Oh. Okay, I'll go. Just come down, come down. Okay. The same thing. Yeah. Keep it in the top. Yeah, this Mangalacharana is also Yeah. chanted, You start Mataji. with Mangalacharan. Yeah. Till by at 7 o'clock you start. So we have 4 minutes. So I'll just take up one quick for this bhajan. Good evening, Mataji. Hare This Krishna. is Maitri. Hare Krishna. Yes, Mataji. Hare Krishna. What Mataji? Uh, हिंदी में बोलिए चलेगा बोलिए धृतराष्ट्र उवाच अच्छा आपको बोलना है हाँ स्टार्ट करो ना नहीं वो तो चैप्टर 1 आप बोलने वाले हो ना बिफोर दैट मंगलाचरण यू कैन स्टार्ट माताजी इट्स ओनली 3 minutes left no so bhajan is not needed you can start this one Basanti Mataji. Yes, Mataji. So I'll make you Hare host. Krishna. May I leave? Okay. Yeah, I'll make you Yeah, host. Mataji. Oh, but I have to this is recording is there, no? Okay, I'll make you Yes, Mataji. host and then once I make you host then I can leave, okay? Okay, Mataji. Yeah, now you're host. Now let's see whether you can share. That Mangalacharan you can read and give chapter Is that 1. visible, Mataji, to you? Yes, it is visible. Okay, then Pray. I'll continue from here, Mataji. So shall I leave, Mataji? Okay, Mataji. Yeah, thank you. Hare Krishna. Hare Krishna, Mataji. Hare Krishna. ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपाय कदा मह्यं ददाति स्वपदान्तिकं वन्देऽहं श्रीगुरो श्रीयुतापदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं सग्रजाम् तं सहागना रघुनाथानिं वेतं तं सजीवं साद्वैतं सावधूतं परिजाना साहितं कृष्ण चैतन्य देवं श्रीराधा कृष्ण पदान् सहागना ललिता श्री विशाखान् नमो ओम विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन् इति नामिने नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यादेशतारिणे नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवे सिद्धान्त सरस्वती नामिने श्री वृषभाना देवी दयिताया कृपाब्धे कृष्णसम्बन्धविज्ञानदायिने प्रभा नमः माधुर्योज्ज्वला प्रेमध्य श्रीरूपानुगभक्तिद श्रीगौरा करुणाशक्ति विग्रहाय नमोऽस्तु ते नमस्ते गौरवाणी श्रीमूर्तये दीनातारिणे रूपानुगा विरुद्धापा सिद्धान्ताध्वान्तरहारिणे नमो गौरा किशोराय साक्षाद्वैराग्यमूर्तये विप्रालम्बारसाम्भोधे पादाम्बुजाये
या ते नमः। नमो भक्ति विनोदाय सच्चिदानन्दनामिने गौरशक्तिस्वरूपाय रूपानुगावराय ते गौराविराभवा भूमे स्वां निर्देस्ता सज्जनप्रियः वैष्णवा सार्वभौमा जगन्नाथाय ते नमः। वाञ्छाकल्पतरुभयश्च कृपा सिन्धुवय एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमो महावदान्याय प्रदायते कृष्णाय कृष्णचैतन्य नाम्ने गौरत्विषे नमः। पञ्चतत्त्वात्मक कृष्णं स्वरूपकं भक्तावतारं भक्ताख्यां नमामि भक्तसत्तिताम्। हे कृष्ण करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिकान्ता राधाकान्ता नमोऽस्तुते। जयतां सुरातौ पङ्गुर्मम मन्दमते गति मत्सर्वासपादाम्भोजौ राधामदन मोहनौ द्वियाद्वृन्दारण्यकल्पा धूमाधूहा श्रीमद्रत्नाग रासिंहासना स्तौ श्रीमद्राधा श्रीलगोविन्दे देवौ श्रेष्ठालिब्धि सेव्यामनौ स्मरामि श्रीमान् रसारसारम्भे वंशीवर्ता तथा स्थितः कृशान् वेणुस्वनैर्गोपैर्गोपीनाथतः श्रिये स्तुना तप्त काञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। श्रीकृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृन्द हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्णा माता जी। हरे कृष्णा। Hare Krishna, may I continue, Mataji? Mataji, you are going to recite chapter 1, Mataji. धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे सामवेतायुत्सवः मामका पाण्डवश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्टतु पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्यमुपसङ्गम्य राजवचनम् अब्रवीत्। पश्येत्तां पाण्डुपुत्राणाम् आचार्य महतीं चमून् व्यूढं द्रुपदपुत्रेण तव शिष्येण धीमति। अत्र शूरमहेश्वास भीमार्जुना समायुधि युधानो विराटस्य द्रुपदस्य महारथा दुष्टकेतस्यैकिताना काशीराजस्य वीर्यवान् पुरुजित् कुन्तिभोजस्य सैभ्यस्य नरपुङ्गवान् युद्धमौजस्य विक्रान्ता युद्धमौजस्य वीर्यवान् सौभद्रो द्रुपदेयस्य सर्वे एव महारथा। अस्माकं तु वसिष्ठाय तन्निभोजन् द्विजोत्तमा नायका मम सैन्यस्य सनार्थं तन् ब्रवीमि ते। भवान् भीष्मस्य कर्णस्य कृपस्य समतिं जय अश्वत्थामविकर्णस्य सौमदत्तेस्तथैव च अन्येषु भगवान् शूर मदत्ते त्यक्तजीविता नानाशास्त्रप्रहरणा सर्वे युद्धविशारदा। अपर्याप्तं तदस्माकं बलं भीमाभिरक्षितं पर्याप्तं तु देमेस्ते बलं भीष्माभिरक्षितम्। अन्येषु च सर्वेषु यथा भागम् अवस्थिता भीष्मम् एवाभिरक्षन्तु भवन्ते सर्व एव हि। तस्य सञ्जयेन हर्षं कुरु वृद्धा पितामहः सिंहनादं विनोदस्य शङ्खं दद्मो प्रत्यक्पवान्। तथा शङ्खश्च भैर्यश्च बाणवानकं गोमुखा साहसैभ्यन्तसा शब्दे तुमुलोऽभवत्। तथा श्वेते हैरुक्ते महती चन्दनस्मितौ माधवा पाण्डवश्चैव दिव्यो शङ्खो प्रदध्मतु। पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय पौण्ड्रं दद्मो महाशङ्खं भीमकर्मावृकोदरा। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवस्य सुघोषा मणिपुष्पका
कश्यस्य परमेश्वासा शिक्किन्दी च महारथा दुष्टधर्मं विराटस्य शक्तिश्च पराजिता द्रौपदो द्रुपदेयस्य सर्वेषां पृथ्वीपते सौभद्रस्य महाबाहु शङ्खं दद्मो पृथक् पृथक् सगोऽसु धृतराष्ट्राणां हृदयानि विदारयत् नैब्यस्य पृथिवीं सेवातुं लोभ्यानुनादयन् अतावभिस्थितान् दृष्ट्वा दासानां कपिध्वजे प्रवते सहस्रसम्पाते धनुर्युद्धमपाण्डवा ऋषिकेशं तदा वाक्यमिदं महामहीपते अर्जुन उवाच सैन्ययोरुभयोर्मध्ये रथं स्थापयामि अच्युत यादविस्य निरीक्ष्येऽहं योद्धुकामान् अवस्थितः कैर्मया सह योद्धव्यमस्मिन् रणसमुद्यमे योत्स्मान् अवीक्ष्येऽहं एतन्त्र समागते धृतराष्ट्रस्य दुर्बुद्युद्धे प्रिया चिकित्सवा संजय उवाच एवमुक्तो ऋषिकेशो गूढकेशेन भारत सैन्ययोरुभयोर्मध्ये स्थापयेत् रथोत्तमम् भीष्मद्रोण प्रमुखते सर्वेषां च महीक्षितम् उवाच पार्थ पश्येतां सामवेदं कुरूनिति तथा पश्यत् स्थितिं पात्रा पिता नता पितामहः आचार्यान् मथुरान् भद्रा पुत्रान् पौत्रान् चिकिंस्तथा स्वसुरान् सुधरश्येव सैन्ययोरुभयोरपि तं समीक्ष्य कौन्तेय सर्वान् बन्धून् अवस्थिता कृपया पर्याविष्टु विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वा एवं स्वजनं कृष्ण योत्स्मं समुपासते सिद्धान्ति मम गात्राणि मुखं च परिशिष्यति वेपतस्य शरीरो महर्षस्य जायति गाढ्यं शास्त्रसम्पहत्वक् चैव परिज्ञान्ति न च शङ्कोमि अवस्थितुं भ्रामिते च विमना निमितानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वक् स्वजनमहवे न काङ्क्षा विजयं कृष्ण न च राज्यं सुखानि च किं नो राजेन्द्र गोविन्द किं नो भोजीवितानव अस्मिन् अर्थकाङ्क्षिष्टं नो राज्यं भोगसुखानि च तायं वसिष्ठायुधे प्राणां त्यक्तनानि च आचार्यान् पितरः पौत्रस्तथैव च पितामहः मातुलान् ससुरान् पात्रस्नेह सम्बन्धस्थ एतन्न हन्तुमिच्छामि काण्डोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हन्तुं किं नो महीक्षितम् नितया धृतराष्ट्रान् कपित् श्लेष माधव जनार्दन पापमस्पृश्य अस्मिन् हतन् अततया तस्मिन्नर्हा विजयं हन्तुं धृतराष्ट्रस्य बान्धवः स्वजनं हि कथं हत्वक् सुखात् श्लेष माधव यदि अपि एतन्न पश्यन्ति लोभपाहत चेतसा कुलाकश्च कथं दोषं मित्रदोना च पथकं कथं न जयनम् अस्माभिः पापः अस्मिन् निवर्तितुं कुलाकश्च कथं दोषं प्रपद्याब्धि जनार्दन कुलाकश्च प्रणयान्ति कुलधर्मस्य सनातन धर्मे नष्टे कुलकृष्टो अधर्मोऽभिवन्त्वितः अधर्मोऽभिवन्त् कृष्ण परिज्ञान्ति कुलस्त्रियः स्त्रीषु दृष्टसु वर्णेय जायति वर्णशङ्कर शङ्करो नरकेव कुलज्ञानं कुलस्य च पातानि पित्रोः चेसन् लोपपिण्डोकक्रिया दोषरेत कुलज्ञानं वर्णशङ्करकारक उच्यजान्ति जातिधर्म कुलधर्मस्य शाश्वता उत्सानं कुलधर्माणां मनुक्षायं जनार्दन नरके नित्यं वासो भवेत् अनुशुश्रुमा अहोपातमहत्पापं कर्तुं व्यवस्थितव्यायं यद् राजसुखे लोभेन हन्तुं स्वजनम् आत्म यदि मम प्रतिकारम् अस्मिन् शास्त्रपाणया धृतराष्ट्ररण्युस्तन्मे काङ्क्ष्य भवेत् संजय उवाच एवमुक्तो अर्जुन शङ्के उपाविशत् विसर्ज्य चापं शोकसंनिघ्नमानसः हरे कृष्ण हरे कृष्ण माताजी। Sucharita Mataji, are you going to recite second chapter? Hare Krishna Mataji. Hare Krishna Mataji. Mataji will recite on second chapter. ओम श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः।
సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదనః. శ్రీభగవానువాచ కుతస్త్వాకష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టమస్వర్గ్యం అకీర్తికరమర్జున. క్లైబ్యం మాస్మగమపార్థ నైతత్వయుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్తోత్తిష్ట పరంతప. అర్జున ఉవాచ కథం భీష్మమహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభిః ప్రతియోత్స్యామి పూజార్హా వరిసూదన. గురూన్ హత్వా హి మహానుభావాన్ శ్రేయో భోక్తుం భక్ష్యమహిపీహ లోకే హత్వార్థకామాస్తు గురూనిహైవ భుంజీయ భోగాన్ రుదిరత్ ప్రదిగ్ధాన్. నైతద్విద్మ కతరన్నో గరీయో యద్వా జయేమ యది వా నో జయేయుః. యానేవ హత్వా న జిజీవిషామః తేవ స్థితా ప్రముఖే ధార్తరాష్ట్రాः. కార్పణ్యదోషోపహత స్వభావः పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాः. యచ్ఛ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం శాధి మాం త్వాం ప్రపన్నం. నహి ప్రపశ్యామి మమాపనుద్యాత్ యచ్చోకముచ్చోషణమింద్రియాణం అవాప్య భూమా వసపత్న వృద్ధం రాజ్యం సురాణామపి చాధిపత్యం. సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోస్న ఇతి గోవిందం ఉక్త్వా తూష్ణీం బభూవః. తమువాచ హృషీకేశః ప్రహసన్నివ భారత సేనయోరుభయోర్मध्ये విషీదంతమిదం వచః. శ్రీభగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ భాషసే గతాసు న గతాసూం చ నానుశోచంతి పండితాః. న త్వేవాహం జాతు నాసం న త్వం నేమే జనాధిపాః న చైవ న భవిష్యామః సర్వే వయమతః పరం. దేహినోऽస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తిః ధీరస్తత్ర న ముహ్యతి. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయినో నిత్యాః తాం స్థితిక్షస్వ భారత. యం హి న వ్యతయంత్యేతే పురుషం పురుషర్షభ సమదుఃఖ సుఖం ధీరం సౌమృతత్వాయ కల్పతే. నా సతో విద్యతే భావో నా భావో విద్యతే సతః ఉభయోరపి దృష్టోంతః త్వనయోస్తత్వదర్శిభిః. అవినాశి తు తద్విద్ధి येन సర్వమిదం తతం వినాశమవ్యయస్యాస్య న కశ్చిత్ కర్తుమర్హతి. అంతమంత ఇమే దేహా నిత్యస్యోక్తా శరీరిణః అనాశినో ప్రమేయస్య తస్మాద్యుధ్యస్వ భారత. యయేనం వేత్తి హంతారం యశ్చైనం మన్యతే హతం ఉభౌ తౌ న విజానీతో నాయం హంతి న హన్యతే. న జాయతే మ్రియతే వా కదాచిన్నాయం భూత్వా భవితా వా న భూయః. అజో నిత్య శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే. వేదా వినాశినం నిత్యం యయేనమజమవ్యయం కథం స పురుష పార్థ కం ఘాతయతి హంతికం. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాన్ని విహాయ జీర్ణాని అన్యాని సంయాతి నవాని దేహి. నైనం ఛిన్నంతి శస్త్రాణి నైనం దహతి పావకః న చైనం క్లేదయంత్యాపో న శోషయతి మారుతః. అచ్ఛేద్యోయమదాహ్యోయం అక్లేద్యో శోష్యేవ చ నిత్య సర్వగతస్థాణుః అచలోయం సనాతనః. అవ్యక్తోయమచింత్యోయం అవికార్యోముచ్యతే. తస్మాదేవం విదిత్వైనం నానుశోచితుమర్హసి. అత చైనం నిత్యజాతం నిత్యం వా మన్యసే మృతం తథాపి త్వం మహాబాహో నైవం శోచితుమర్హసి. జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మ మృతస్య చ తస్మాదపరిహార్యేతే న త్వం శోచితుమర్హసి. అవ్యక్తాదీని భూతాని అవ్యక్తానిధనాన్యేవ అవ్యక్తాదీని భూతాని అవ్యక్తమధ్యాని భారత అవ్యక్త నిధనాన్యేవ తత్ర కా పరిదేవన. ఆశ్చర్యవత్ పశ్యతి కశ్చిదేనం ఆశ్చర్యవద్ వదతి తథైవ చాన్యః. ఆశ్చర్యవచ్చైనమన్యః శృణోతి శ్రుత్వాప్యేనం వేద న చైవ కశ్చిత్. దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత. తస్మాత్ సర్వాణి భూతాని న త్వం శోచితుమర్హసి. స్వధర్మమపి చావేక్ష్య న వికంపితుమర్హసి. ధర్మ్యాద్ధి యుద్ధాత్ శ్రేయోన్యక్షత్రియస్య న విద్యతే. యదృచ్ఛయా చోపపన్నం స్వర్గద్వారమపావృతం సుఖినః క్షత్రియా పార్థ
लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययं सम्भावितस्य च कीर्तिः मरणादतिरिच्यते भयाद्रनादुपरतं वंश्यं ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि येषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखाः नन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरता पार्थ नान्यदस्तीति वादिनः कामात्मनः स्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया पहूतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उतपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्य सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धि योगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणा फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तांसि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधानवचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभाषेत किमासीत व्रजेत किं श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मनं तुष्टः स्थितप्रज्ञोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तत्तत् प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषयामि निवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः नशे यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिताः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते
नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचलप्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः सा शान्तिमधिगच्छति येषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा श्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः हरे कृष्णा कृष्णा हरे कृष्णा हरे कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे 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 कृष्णा हरे कृष्णा कृष्णा हरे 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 राम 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 हरे हरे ధన్యవాదాలు మాతాజీ హరే నందిని కృష్ణ మాతాజీ హరే కృష్ణ మాతాజీ ప్రణామాలు. ఓం yes మాతాజీ ఓకే. ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. శ్రీమద్ భగవద్గీత అత తృతీయోధ్యాయः కర్మయోగः కర్మయోగము. అర్జున ఉవాచ ధ్యాయసి చేత్ కర్మణస్తే మత్తా బుద్ధిర్జనార్దన తత్కిం తత్ తత్ తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ యామిశ్రేణేవ వాక్యేన బుద్ధిం మోహయసీవ మే తదేకం వద నిశ్చిత్య येन श्रेयोः माप्नुयाम्. श्रीभगवान् उवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यस्यासनादेव सिद्धिं समधिगच्छति. न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते. यस्तीन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते. नियतं कुरु कर्मत्वं कर्मज्यायो ह्यकर्मणः शरीरायात्रापि च तेन प्रसिद्ध्येद कर्मणः. यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः. तदर्थं कर्म कौन्तेय मुक्तः सङ्गः समाचर. सह यज्ञा प्रजाः पृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वमेष ओस्त्विष्टकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यता. इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान प्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः. यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुजन्ते त्वगं पापा ये पचन्त्यात्मा कारणात्. अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मा समुद्भवः. कर्म ब्रह्मोद्भवं विद्धि ब्रह्मक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्. एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः अगायुरिन्द्रिया रामो मोघं पार्थ स जीवति. यस्त्वात्मारतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते. नैव तस्य कृते नार्दो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कच्चिदर्थव्यपाश्रयः. तस्मादसक्तः सततं कार्यं कर्म समाचर. असक्तो
ह्यचरन् कर्म परमाप्नोति पूरुषः कर्मणैव हि संसिद्धम् अस्तिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि अहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मानुष्यः पार्थ सर्वशः उच्चिदेयुरिमे लोकान् कुर्यां कर्म चेदहं शङ्करस्य च कर्ता सामुपाख्यम् उपान्यामि माः प्रजाः सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वां तथा आसक्तः चिकुर्षिर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेद ज्ञानां कर्मसङ्गिनां जोष यच्चर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारा विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणा सम्मूढाः सज्जन्ते गुणकर्मसु तान कृत्स्नाविदो मन्दान् कृत्स्नाविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यास्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धवन्तो न सूयन्तो मुच्यन्तेऽपि कर्मभिः एत्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टनचेतनः चेतसः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियास्तेन्द्रियास्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ यस्य परिपन्दिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भूयवः अर्जुन उवाच अत केन प्रयुक्तोऽयं पापं चरति पूरुषः अविच्छिन्नमपि वार्ष्णेया बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणम् धूमेनाव्रियते वह्निः यथा दर्नो मलेन च यतोल्बेनावृतो गर्भस्तदा आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेण नलेन च इन्द्रियाणि मनोबुद्धिः स्यादिष्टानमुच्यते एतैर्विमोहयत्येषा ज्ञानमावृत्य देहिनम् तस्मात्त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं व्रजहि ह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्यहुः इन्द्रियेभ्यः परं मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्थाभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ओम तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोग नामः तृतीयोऽध्यायः हरे कृष्ण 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 हरे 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 राम हरे राम हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम
రామ రామ హరే హరే కృష్ణ మాతాజీ ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ఓం శ్రీ పరమాత్మనే నమః. అథ చతుర్థోऽధ్యాయः దానకర్మసన్న్యాసయోగः. శ్రీభగవాన్ ఉవాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలేనేహ మహతా యోగో నష్టః పరంతప. स एवायं मया ते विद्या योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्. अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः फलमेतद्विजानीयं त्वमौदौ प्रोक्तवानिति. श्रीभगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप. अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया. यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे. जन्म कर्मा च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन. वीतरागाभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्. मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्ता इह देवताः. क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा. चतुर्वर्ण्यं मया सृष्टं गुणकर्मा विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम्. न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न सबध्यते. एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः. तत्ते कर्म प्रवक्ष्यामि यत्नात्वा मोक्ष्यसे शुभात्. कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः. कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत्. यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः नानाग्निदग्धकर्माणं तमाहुः पण्डितं हृदा त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्याभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत्तचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वान्नाप्नोति किल्बिषम्. यदृच्छालवसंसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि सा निबध्यते. गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते. ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्राह्मणाहुतं ब्रह्मैवातेन गन्तव्यं ब्रह्मकर्म समाधिना. दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञे नावोपजुह्वति. श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्या इन्द्रियाग्निषु जुह्वति. सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते. द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः. अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानागतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः
प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यदविघ्नो यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्मा सनातनं नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्वित्ति प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानिनः सत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैतांसि समित्नोऽग्नि भस्मसात् कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तदा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञाश्च श्रद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणां ज्ञानसञ्छिन्नः संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतां हृतस्थं ज्ञानस्थितात्मनः चित्त्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्ण माताजी। हरे कृष्ण Please continue. श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता पंचमोऽध्यायः कर्म संन्यास योगः। अर्जुन उवाच संन्यासं कर्मण कृष्ण पुनरोग्यं च शंससि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि निश्चितं। श्री भगवान् Mataji, this is very low, Mataji. संन्यास कर्म योगश्च निःश्रेयेण सकर्मभौ तयोस्तु कर्म संन्यास्यात् कर्मयोग विशिष्यते। ज्ञेयः स नित्य सन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोग पृथग्भाला प्रवदन्ति न पंडिताः एकमप्यस्य स्थितं सम्यक् विन्दते फलं यत् सांख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं सांख्यं च योगं च यः पश्यति न स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तु अयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि लिप्यते नैव किञ्चित् करोमीति युक्तो मन्यते तत्त्ववित्। पश्यन् कृष्णन् श्रुषन् जिघ्रन् गच्छन् स्वपन् स्वशन् प्रलपन् विजृशन् गृह्णन् उन्मिषन् निमिषन् नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्ते इति धारय। ब्राह्मणाध्याय कर्मणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्र मीमांसा कायेन मनसा भूत्वा केवल ऐन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वा शुद्धये। युक्तः कर्म फलत्यक्ता शान्ति आप्नोति नैष्ठिकम् अयुक्तकामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा संन्यासात् सुखं वशी
नवद्वारे पूरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफल संयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः आग्नेन नावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तज्ज्ञानं येषां नाशित आत्मनः तेषामदित्य यज्ञानं प्रकाशयति तत्परं तद्बुद्धया स्थितात्मनः तन्निःशास्त्रपरायणः गच्छन्तं पुनरावृत्तिं ज्ञाननिर्धून् कल्मषा विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिता समदर्शिना इहैव तैर्नितः सर्गो येषां साम्य स्थितं मनः निर्दोषी समं ब्रह्म तस्मात् ब्राह्मणी ते स्थिताः न हृष्यसि प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं स्थिरं बुद्धिं रसमूढो ब्रह्म विद्ब्रह्मणि स्थितः ब्राह्म्यस् बाह्यस्पर्शेषु स्वस्तेषु सक्तात्मा विन्दतात्मनि यत्सुखं न ब्रह्मयोगयुक्तात्मा सुखम् अक्षयमश्नुते यो हि संस्पर्श भोग दुःखा योनय एव ते आद्यन्तवतं कौन्तेय नस्तेषु रमते बुधः शक्नोति हैव यशोडुं प्राक्य शरीर विमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः सुखी नरः योत्सुखो रामः तथान्तर ज्योतिरेव यः स योगी ब्रह्म निर्वाणं गच्छति మేడం రాలేదా పనిపడి రాలేదంటే లేట్ అయింది మాకు కల్మషాః చిన్నత్వేమో మేడం రాయట్లేదు మేడం రాస్తాను పెడతాను యతీనాం యత చేతసాం పేమెంట్ అయితే 30,000 చిల్లర ఉంది అంటే మొత్తం ఇవ్వాలని చెప్పిన ఆ పేమెంట్ మా బాగా చేస్తారని అంటున్నారు. సరే ఆ పేమెంట్ మా బాగా చేస్తా అంటే ఇచ్చేస్తా పేమెంట్ అని మాట్లాడుతున్నాను. హరే కృష్ణ పేమెంట్ ఇచ్చేస్తున్నాడు అప్పుడు ఇచ్చా నేను అట్లా కాదు ఆర్డర్ ఇవ్వదు కనుక మ్యూట్ చేయండి మాతాజీ. హరే కృష్ణ. ఎవరు లేకపోతే కనుక మొత్తం ఇవ్వాలి గురుకుల కంపెనీ ప్రభుజీ ప్లీజ్ మ్యూట్ యువర్ సెల్ఫ్. नासाभ्यन्तरचारिणौ यतेन्द्रिय मनोबुद्धिः मुनिर्मोक्ष परायणः विगतेच्छा भयक्रोधः यस्साधा मुक्त एव सः भोक्तारं यज्ञ तपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्म संन्यास योगो नाम पंचमोऽध्यायः. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. आई एम कंटिन्यूइंग माताजी. श्री कृष्ण श्रीमद् गीता षष्ठोऽध्यायः आत्मसंयोग संयमयोगः. श्री भगवान् उवाच अनाश्रित कर्म फलं कार्यं कर्म करोति यः स सन्यासी च योगी च न निरग्निर्च क्रियः यं सन्यासमिति प्राहुः योगं तविद्धि पाण्डवः न ह्यस्य सन्यस्त संकल्पो योगी भवति कश्चन आरुरोक्षोर्मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव समकारणमुच्यते यदा हि इन्द्रियार्थेषु न कर्म स्वनुषज्यते
सर्वसंकल्प सन्यासी योगारूढ़ स्ततोच्यते उद्धरे उद्धरे आत्मानं न आत्मानमपसादयेत् आत्मनैव हन्यन्तो बन्धु आत्मनै रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येन आत्मना आत्मना जितः आत्मनस्तु शत्रुत्वे वर्तत्वे त्वयः शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्ण सुख दुःखेषु तथा मानावमानयोः ज्ञान विज्ञान तृप्तात्मा कूटस्थो विजयेन्द्रियः युक्त इत्युच्यते योगी समलोष्ठास्म काञ्चनः सुहृन् इन्द्रियत्रायुधो दासीन मध्यस्था द्वेष बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जित सततम् आत्मानं रहस्यस्तथा एकाकी यत चित्तात्मा निराशीर परिग्रहः शुचौ देशे परिष्ठाप्य स्थिरं मानस आत्मनः नात्युच्चित्तं नातिनीचं चैलाजिनक कुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रिय क्रिया उपविश्य विश्यासने युञ्ज्नात् योगम् आत्मविशुद्धये समं काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशाश्च न वलयकन्यन् प्रशान्तात्मा विगतदपिः ब्रह्मचारी प्रतिष्ठितः मनः संशयं मच्चित्तो युक्त आसीत मत्परः युञ्जेत् एवं सदात्मनं योगी नियतात्म मानसः शान्तिं निर्वाण परमां मत्संस्था मधिगच्छति नात्यस्य तस्य योगोऽस्ति न च कान्त मनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारं विहारस्य युक्तचेष्टस्य कर्मसु स्वप्नावबोधस्य योग भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवात वावतिष्ठते निस्पृहा सर्व कामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवतस्थो नेङ्गते सोपमा स्मृता योगिनो यत चित्तस्य युञ्जतो योग आत्मनः यत्रो परमेत चित्तं निरुद्धं योगसेवया यत्र चैतात्मा आत्मानं पश्यन् आत्मनि तुष्यति सुखमात्यन्तिकं यत्तद्बुद्धि ग्राह्यम् अतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन्नो स्थितो न दुःखेन गुरुणापि विचालयते तं विद्यादु दुःख संयोग वियोगं योग संजितं न सचि निश्चयेन योक्तव्यो योगो निर्वाण चेतसा संकल्प प्रभावान् कामान् त्यक्त्वा सर्वानशेषतः मनसैनि इन्द्रियग्रामं विनियम्य समन्ततः शनैः उपरमेत् बुद्ध गृहृतिया आत्मसंसद् मन कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चितं मनश्चलं अस्थिरं ततो नियम्य तत् आत्मन्येव वशं नयेत्
प्रशांत मनसंहीनं योगिनं सुखम उत्तमम् उपैति शांत रजसं ब्रह्मभूत कल्मषं युञ्जन्येवं सदात्मानं योगिन विगत कल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूत स्थतम् आत्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि न च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजन्ते कत्वमास्थितः सर्वथा वर्तमानोऽपि स योगो मयि वर्तते आत्मोपमन्ये सर्वत्र समं पश्यति योऽर्जुन सुखं वादि दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्थया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चचलात्वात् सिद्धिं स्थिरां चंचलं हि मनः कृष्ण प्रमाथि बलवद्रुरं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंशयात्मना योग दुष्पाप इति मे मतिः पश्यात्मा तु यातात्मा शिक्षो व्याप्तो उपापायतः अर्जुन उवाच अत हि श्रद्धयोपेत योगच्छलत मानसः अप्राप्य योग संसिद्धिं कां गतिं कृष्ण गच्छति कच्छिन्नो भय विभ्रष्ट छिन्ना भ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्राह्मणपतिः एतन्ने संशयं कृष्ण चेतो महर्हस्य शेषतः त्वदस्य संशय यस्यास्य चेता न उपपद्यते श्री भगवान उवाच पार्थ नैव मुत्र विनाशश्च विद्यते न हि कल्याणकृत कश्चित् दुर्गतिं तात गच्छति प्राणपुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टो विजायते अथवा योगी नामेव कुले भवति धीमतां ये तद्धि दुर्लभतरं लोके जन्म यदि दृशं तत्र तं बुद्धि संयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धो कुरु नन्दनः पूर्वाभ्यासेन तेनैव ह्रियते हव्यशोऽपि सः जिज्ञासुरपि योगप्य शब्द ब्रह्म तिवर्तते प्रयतात्न तमानस्तु योगी संशुद्धि किल्बिषः अनेक जन्म संसिद्धः ततो याति परांगतिं तपस्विभ्यो दिखो योगी ज्ञानिनोभ्योऽपि मतोऽधिकः कर्माभ्यासाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धवान् भजते यो मां समे युक्ततमो मतः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयोगो नाम षष्ठोऽध्यायः। हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। ओम श्री परमात्मने नमः। अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः। श्रीभगवान् उवाच
मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तत् शृणु ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्यामशेषतः नेह भूयोऽन्यत् ज्ञातव्यामवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कारम् इतीयं मे भिन्ना प्रकृतिरष्टधा अपरेयामितस्त्वान्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धारयते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारया अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं ऋषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागाविवर्जितं धर्माविरुद्धभूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तास्मसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणामयैर्भावैः एभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मया मेतं तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः माययापहृतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्धारी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् सा च मम प्रियः उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थिता सा हि युक्तात्मा मामेवास्तु तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः कामस्तैस्तैर्हृतज्ञाना प्रपद्यन्तेऽन्यदेवताः तं नियममास्ताय प्रकृत्या नियता स्वया यो यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्याचलं श्रद्धां तामेव विदधाम्यहं सतया श्रद्धया युक्तः तस्य राधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसः देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावामजानन्तो मामाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्तेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः मोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे
अर्जुन उवाच किं ब्रह्म किम् अद्वृत्तं किं कर्म पुरुषोत्तम आदिभूतं च किं प्रोक्तम् आदिदेव्यं किम् उच्यते आदियज्ञ कथं को अत्र देहे अस्मि मधुसूदन परण्यकाले च कथं जन्यो अस्ति नित्यामभि श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावो अद्यतम् उच्यते भूत्वा भवोद्भावः करो विसर्गा कर्म संवृता आदिभूतं सर्वभावा पुरुषश्चादिदेव्यतम् आदियज्ञोऽहं को आदियज्ञोऽहम् एवत्र देहे देहावृतं वरा अन्तकाले च मम एव स्मरन् मुक्त्वा कलेवरं याप्रयन्ति समद्भावं यति नस्यत्र संशय यं यं वापि स्मरन् भावं त्यजति अन्ते कलेवरं तं तमेवति कौन्तेय सत्तद्भावभावितः तस्मात् सर्वेषु कालेषु मम अनुस्मर उद्य च मया अर्पितमनो बुद्धिर्मम एवस्य असंयसा अभ्यस्य योगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं यति प्राणुचित्यं कविं पुराणम् अनुशास्तिरानम् अनिव्यंशम् अनुस्मरध्य सर्वस्यादत्रम् अनिचित्तरूपम् आदित्यवर्णं तस्मात् परस्तत् परण्यकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव पूर्वोर्मध्ये परमम् अवश्य सम्यक् सा तं परमं पुरुषम् उप्यति दिव्यम् यद् अक्षरं वेदो विदो विशन्ति यद्यो विधारकः यद् इच्छान्तो ब्रह्माचार्यं चरन्ति तत्ते पदं संग्रहेण प्रवाक्ष्यसे सर्वद्वाराणि संयम्य मनोनिद्र्य च मृडानि अदत्यमान परमम् आस्थितो योगधर्मणाम् ओम इति अक्षरं ब्रह्म व्याहरणं मम अनुस्मरन् या प्रयत्ति त्यजद्देहं सायति परमं गतिम् अनन्यचेतः सततं यो मम स्मरन्ति नित्यशः तस्माहं सुलभात् नित्यायुक्तस्य योगिनां मम उप्यतु पुनर्जन्म दुःखल्यम् अशाश्वतं ननुपवन्ति महात्मान संसिद्धं परमं गता आब्रह्मभुवरल्लोक पुनरद्वित्त अर्जुन मम उप्यतु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुग पर्यन्तम् अहर्यद्भाव ब्रह्माणो विदु रात्रिं युग सहस्रान्तं ते हो अत्र विदोग्नः अव्यक्तः सर्वा प्रभावति अहर आगामि रात्रि आगामि पर्यन्ते तत्रे व्यक्ता संवित्ते भूत्वा ग्राम स एवयम् भूत्वा परिल्यते रात्रि आगामि वसद्भाता प्रभावति अहर आगामि परस्तस्मत् भवो अन्यो अव्यक्तो अव्यक्सनातनः या स सर्वेषु भूतेषु नच्छेषु न विनाश्यति अव्यक्तो क्षार इति युक्तस्तम् आहु परमं गतिं यं पर्यप्य न निवर्तते तद्धर्मः परमं मम पुरुषस्य पार्थ भक्त्या लभ्यस्व अनन्यया यस्यान्तस्तुतानि भूतानि येन सर्वम् इदं ततम् यत्र काले अनन्वृत्तं चैव योगिना प्रयत्तायन्ति तं कालं वक्ष्यामि भरतसभा अग्निज्योतिरः शुक्ला सन्मासा उत्तरायणं तत्र पर्यप्त गच्छन्ते ब्रह्म विदोरः तुमो रात्रिस्तथा कृष्ण सन्मासा दक्षिणायनं तत्र सद्मस्मन् ज्योतिर्योगी पर्यप्त निवर्तते
शुक्लकृष्णे गतिः एते जाहता शाश्वते मते येत्ययति अनन्वृत्तम् अनन्वृत्तेत पुनः नायते स्थिरपार्था ज्ञानं योगी मुच्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भव अर्जुन वेदेषु यज्ञेषु तत्त्वेषु चैव धन्येषु यत् पुण्यफलं प्रतिष्ठम् यतेति तत्सर्वम् इदं विदित्वा योगपरमं स्थितं व्यतिषध्यम् हरे कृष्ण माताजी। हरे कृष्णा। Shall I start, Mataji? Hare Krishna. Hare Krishna, Mataji. Hare Krishna. Shall I start, Mataji? Yes, Mataji. Please continue. हरे कृष्ण। अथ नवमोऽध्यायः परमगुह्यज्ञानयोगः। श्रीभगवान् उवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धधाना पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्सानि सर्वभूतानि न चाहं तेष्वस्थितः न च मस्तानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्सान्नित्युपधारयाम्। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवसं प्रकृतेर्वसात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम्। मोघकर्माणो मोहज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्चतुरव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्रुतो मुखम् अहं क्रतुरहं यज्ञः स्वथाहमहमौषधम् मन्त्रोऽहमहमेव च अहमग्निरहं हुतम् पिता अहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कार रुक्साम यजुरेव च गतिर्भक्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निदानं बीजमव्ययम् तपाम्यहमहं वर्षं निगृह्णानि मृत्सुजामि च तपाम्यहमहं वर्षं निगृह्णामृत्सुजामि च अमृतं चैव मृत्सुज सदसच्चाहमर्जुन। त्रैविद्यमां सोमपापूतपापा यज्ञैर्विश्वास्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मध्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम्। अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेन तश्चवन्ति ते
यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेच्च यान्ति मज्जाजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अस्नामि प्रयतात्मनः यत्करोषि यदस्नासि यज्जुहोषि ददासि यत्तपस्ससि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेव मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपश्यसि तमोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत्सु दुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा सस्वशान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थ व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्राः तेऽपि यान्ति परां गतिं किं पुनर्ब्रह्मणा पुण्या भक्ता राजर्षयस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मत्याजी मां नमस्कुरु मामै वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे परमगुह्यज्ञानयोगो नाम नवमोऽध्यायः हरे कृष्ण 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 हरे हरे कृष्ण हरे हरे राम हरे राम हरे राम राम हरे राम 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 हरे हरे अथ दशमोऽध्यायः भगवद्विभूतियोगः श्रीभगवान् उवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वसः यो मामज मनादिं च यो मामनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिज्ञानमसम्मोहः क्षमा सत्यं दमः समः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथक्विदाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा च ता येषां लोक इमाः प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सो विकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतः प्राणा बोधयन्तः परस्परं कथयन्तश्च मां कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वताम् अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव प्रविशि मे सर्वमेतत् श्रुतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवान् दानवाः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्वां वाप्यतिष्ठति कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽपि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिः शृण्वतो नास्ति मे मृतम् श्रीभगवान् उवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशी वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनसश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षराक्षसां
वसूनां पावकश्चास्मि मेरुशिखरिणामहं पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मि एकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमास्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमाश्चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयस्य पक्षिणां पवनः पवतामस्मि रामः शस्त्रभृतामहं जशानां मकरश्चास्मि स्तोतसामस्मि जाह्नवी स्तोतसामस्मि जाह्नवी पवनः पवतामस्मि रामः शस्त्रभृतामहं जशानां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुनम् अध्यात्मविद्या विद्यानां वादः प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यतां कीर्तिश्रीवाक्षनारीणां स्मृतिर्मेधा धृतिक्षमा बृहत्सामा तथा साम्नं गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं ऋषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुसना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यस्यात्मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तु देशतः प्रोक्त विभूतिर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तच्च देवावगच्छत्वं मम तेजोंस सम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टाप्याहमिदं कृष्णम् एकांसेन स्थितो जगत् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भगवद्विभूतियोगो नाम दशमोऽध्यायः हरे कृष्णा कृष्ण कृष्ण हरे हरे कृष्णा हरे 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 राम हरे राम राम हरे हरे अथ एकादशोऽध्यायः विश्वरूपयोगः अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत् त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरसो मया त्वत्तः कमलपत्राक्ष महात्म्यामपि चाव्ययम् एवमेतद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तमम् मन्यसे यदि शक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवान् उवाच पश्य मे पार्थरूपाणि शतशोथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्चाश्चर्याणि भारत इहैकस्यं जगत्कृष्णं पश्चाद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्रष्टुमिच्छसि न तु मां शक्यते द्रष्टुम् अनन्येनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच
एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुतं दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभक्तमनेकथा अपश्यत्येव देवस्य शरीरे पाण्डवस्तथा ततः स विस्मया विष्णो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषताम् अर्जुन उवाच पश्यामि देवांस्तव देवतेः सर्वांस्तथा भूत विशेषसङ्घान् ब्रह्माण्डमेशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपम् किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलर्काद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानम् त्वमव्ययः शाश्वतधर्मगोप्तो सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुतासवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्गा विशन्ति केचित् भीता प्राञ्जलयो गृह्णन्ति स्वस्त्वीतृत्या महर्षिसिद्धसङ्घा स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च सात्या विश्वेस्मिनो मरुतश्चोष्मपाश्चां गन्धर्वयक्षासुरसिद्धसङ्घा वीक्षन्ते त्वं विस्मिताश्चैव सर्वे वीक्षन्ते त्वं विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहूदरं बहुदंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तथाहम् नभः स्पृशं दीप्तमनेकवर्णं व्याप्ताननं दीप्तविशालनेत्रं दृष्टा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि समं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्टैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्गैः भीष्मद्रोणः सूतपुत्रस्तथासौ सहस्मधीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विसन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवो भुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विसन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विसन्ति नासाय समृद्धवेगाः तथैव नासाय विसन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलिह्यसेऽग्रसमाना समन्तात् लोकान् समग्रान् वदनैज्वलब्धिः तेजोभिरापूर्वजगत् समग्रम्